नमामि शम्भु पुरुषं पुराणं नमामि सर्वज्ञं पारभावं नमामि रुद्रं प्रभुमच्युतं नमामि सर्वं शिरसा नमामि नमामि सर्वं शिरसा नमामि नमामि देवं परं व्ययं तं उमापतिं लोकगुरुं नमामि नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि नमामि रोगापहरं नमामि नमामि कल्याणं अचिन्त्यरूपं नमामि विश्वोदद्वबीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि नमामि संहारकरं नमामि नमामि गौरी प्रियमव्ययं तं नमामि नित्यक्षरमक्षरं तं नमामि नित्यं क्षरमक्षरं तं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि त्रिलोचनं तं शिरसा नमामि नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि नमामि दातारं वीप्सितानां नमामि सोमेशमुमेशमादौ नमामि सोमेशमुमेशमादौ नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सदसद्व्यतीतं नमामि तं पापहरं नमामि नमामि तं पापं हरं नमामि नमामि विश्वस्य हिते रतं तं नमामि रूपापि बहुनि धत्ते यो विश्वगोपता सदशत्प्रणीता नमामि तं विश्वपतिं नमामि नमामि तं विश्वपतिं नमामि यगेश्वरं सम्प्रति हाव्यकव्यं तथा गतिं लोक सदाशिवो यः आराधितो यश्च ददाति सर्वं नमामि दानप्रियमेष्टदेवं नमामि दानप्रियमेष्टदेवं नमामि सोमेश्वरं स्वतन्त्रं उमापतिं तं विजयं। नमामि विघ्नेश्वर नन्दिनाथं पुत्रं प्रियं तं शिरसा नमामि। पुत्रं प्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमिसमेढ्यम् उमाधमं देववरं नमामि। उमाधमं देववरं नमामि। नमाज्यजादिश पुरन्दरादि शूराशुरर्चेत् पादपाद्यं नमामि देवी मुखवादनानानं इच्छार्थमक्षे त्रियतयं ययेक्षेत्। पञ्चामृतरगन्ध सुधूपदीपै विचित्रपुष्पैर्विविधश्च मन्त्रैः अनन्प्रकारै सकलोपचारै समपूजितं सोममहं नमामि। समपूजितं सोममहं नमामि। नमामि शम्भु पुरुषं पुराणं नमामि सर्वज्ञं पारभामं नमामि रुद्रं प्रभुमक्षयं तं नमामि सर्वं शिरसा नमामि। नमामि सर्वं शिरसा।